नमो नमः। नमस्कारः। पुनः एकवारं महामति प्राणनाथ संस्कृत विद्यापीठ द्वारा आयोजितायां प्राक्शास्त्रीकक्षायां भवतां सर्वेषां हार्दं स्वागतम् अस्ति। विशेषतया अद्य अस्माकं गुरुवर्यः आकाशनीलं महोदयः गोविन्दमहोदयः समागतः वर्तते। अस्मिन् अवसरे अस्माकं छात्रान् यथा योग्यं संबोधनं करोतु इति महोदयम् आकाशनीलं गोविन्दमहोदयवर्यम् अहं निवेदयामि। अग्रे कक्षां स्वीकरोतु इति। अस्तु, प्रणामाः। वर्य एकं निवेदनं, तस्य पास्वर्ड् केवलं पास्वर्ड् एव तस्य ददातु। मम छात्रेभ्यः अपि अहम् एतत् लिङ्क् दत्तवान् अस्मि। प्रातः योगविषये अस्माकं संस्कृतकक्षा चलति। तत्र छात्राणाम् अपि लाभाय भवेत् इति कृत्वा अहं तेषां वर्गमध्ये मेसेञ्जर् वर्गमध्ये स्थापितवान्। परन्तु ऐफोन् द्वारा अत्र प्रवेष्टुं वैफै एतस्य पास्वर्ड् अपेक्षितं भवति, लिङ्क् द्वारा न भवति। अतः मम मेसेञ्जर् मध्ये भवान् पास्वर्ड् ददातु। तेषु मध्ये अपि कतिचित् आगन्तुम् इच्छन्ति वा इति। अस्तु, तर्हि अहं तत्र भवान् वदन् भवतु, अहं प्रेषयामि तावति काले। समीचीनम्। अस्तु, अहम् एकं श्लोकं पठामि। शान्तं शाश्वतमप्रमेयमनघं निर्वाण शान्तिप्रदं ब्रह्मा शम्भु फणीन्द्र सेव्य मनीषं वेदांत वेद्यं विभुं रामाख्यं जगदीश्वरं सुरगुरुं माया मनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिं कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। सर्वेभ्यो नमस्कारः, प्रणामः। मम महत् सौभाग्यमस्ति यत् अहं मध्ये मध्ये गुरुः विमल दाहाल वर्यस्य सख्यबलात् युष्माकं पुरतः आत्मानं प्रकट्य किञ्चित् वक्तुं यतिष्ये। अद्यापि अहं युष्माकं कृते केवलम् एकं लघुकं विषयं संस्कृतस्य एकं व्याकरणगतं विषयम् आदाय इति न, केवलं संस्कृतं किमर्थम् अध्येतव्यं, का वा आवश्यकता अद्यत्वे एतावति आधुनिके काले संस्कृतस्य किं वा प्रयोजनम् इत्यादिषु सन्दर्भेषु किञ्चित् विवक्षुरस्मि। अहं प्रायशः संस्कृतेन वदामि। यत्र युष्माकं स्पष्टतया प्रतिपत्तिर् न भवति, मम विचाराः सुस्पष्टं नैव प्रतिपादिताः इति मम विचारः भवेत् चेत् अहं भाषान्तरम् आश्रित्य अपि स्वकीयं विचारं स्पष्टीकर्तुं यतिष्ये। अस्तु, भवन्तः कियत् जानन्ति अद्यपर्यन्तं महामति प्राणनाथ संस्कृत विद्यापीठस्य एतावति उत्तमे प्रकल्पे स्थित्वा भवन्तः किं किं ज्ञातवन्तः इति अहं न जानामि। परन्तु संस्कृतस्य भाषिकम् एकम् आन्दोलनं चालयितुं, संस्कृतस्य भाषिकम् एकं विपुलम् आन्दोलनम् अस्मिन् देशे सुमहत् आवश्यकम् अस्ति। किमर्थम् इति चेत्, यदि भाषा जीवति, भाषारूपेण संस्कृतं वयं स्वीकुर्महे चेत् संस्कृत वाङ्मये स्थितं सर्वमपि माधुर्यं, सर्वमपि तत्रत्यं ज्ञानं वयम् आसादयितुं प्रभवामः। भाषा ज्ञानाभावे यदि केवलं वयं श्लोकान् पठामः, मन्त्रान् पठामः, भागवतं पठामः, एकम् एकं ग्रन्थं पठामः, परन्तु संस्कृतं न पठामः, संस्कृतमाध्यमेन न पठामः चेत् न शोभनं। तस्य स्वारस्यं तावत् न भवति, स्वादुता महती न भवति। अतः केवलं कार्यचालनमात्रं भवति, काम चलाऊ इति। अतः संस्कृतेन भाषितव्यम्। इदानीं युगस्य आवश्यकता अस्ति, संस्कृतेन वक्तव्यम्। अहं प्रातः 5 वादने उत्तिष्ठामि, देवदर्शनं करोमि, ध्यानं करोमि, स्नानं करोमि, चायं पिबामि, श्रीकृष्णं भगवन्तं स्मरामि, अहं भागवतं पठामि, अहं एवं रूपेण भवन्तः संस्कृतेन सरलैः वाक्यैः व्यवहारं कर्तुं यतन्ताम् इति मम
हार्दोनुरोधो वर्तते, हार्दिकः कश्चित् अनुरोधोऽस्ति, भवन्तः तथा कर्तुं शक्नुवन्ति। दृश्यताम् किमर्थं हठधर्मिता केवलं संस्कृतेन उक्ते सति किं भवति इति। अत्र एकः किञ्चित् अहम् एतत् प्रेषयामि, एतत् एकत्र प्रेषयामि, महोदयवर्येण किञ्चित् प्रेषितमस्ति। तस्य पास्कोड् केवलम् एकम् अस्ति वा? आं अस्तु तावदेव समीचीनं। तावदेव वर्य। अस्तु साधु साधु, कण्ठशोषणं जातं, किञ्चित् जलं पीत्वा पुनः अहम् अनुवर्तयामि। अस्तु, अद्य व्याख्यानम् अस्ति, तत्र संस्कृतेन भाषितं भाषणं श्रोतुं भवन्तः अभ्यासं कुर्वन्तु। यते अवगच्छन्ति येषु दिवसेषु सरलतया समीचीनं। भाषिते सति सम्यक् रूपेण अवगच्छन्ति। अस्तु, अग्रे गम्यतां महोदय। संस्कृतेन भाषितव्यम् इति अस्माकम् आदौ आदिमं कर्तव्यम्, आदिमं ध्येयं। किमर्थं भाषितव्यम्? नेपाली भाषया भाषिते सति न भवति वा? कार्यं न चलति वा? आङ्ग्लभाषया कार्यं न चलति वा? तन्नाम कार्यं चलति, परन्तु संस्कृतवाङ्मयाधारितं वर्तते सर्वमपि ज्ञानम्। इति केवलं वयं दर्पं न कुर्मः। यद्यपि संस्कृतपण्डितानाम् एकः आग्रहो दृश्यते, कीदृश आग्रहः इति चेत् सर्वं संस्कृते अस्ति, सर्वं शास्त्रेषु उपनिबद्धं वर्तते, अस्माकं वेदेषु स्थितं गूढं ज्ञानम् आसाद्य एव वैज्ञानिकाः विमानानि रचयितुं समर्थाः अभूवन्, एवं अस्माकं ज्ञानम् आसाद्य एव आधुनिकम् उपकरणं यद्यदपि जायते तत्सर्वमपि अस्माकं प्राच्य ज्ञानबलात् तैः आसादितम् इति वयम् आत्मरमणं कुर्मः। तथा न, तेषामपि आधुनिक वैज्ञानिकानामपि आधुनिकजगतः अपि साहाय्यम् अस्माभिः स्वीक्रियते, मिथः सम्बन्धः अपेक्षते। केवलं संस्कृतज्ञाः आधुनिकं विज्ञानमपि न निन्देयुः, ते अपि संस्कृतज्ञानं न निन्देयुः, एवं मिथः साहचर्यं समन्वयभावः नूनम् अपेक्षते। मम कथनस्य तात्पर्यं वर्तते, यदि भवान् भाषासु दृढीमानम् आनेतुं, भाषासु दार्ढ्यम् आनेतुं प्रौढिमा भवति किल भाषायां, प्रौढिमानं स्वकीयभाषायाम् आविष्कर्तुं भवान् चेष्टते चेदपि संस्कृतम् अन्तरा न, उपायान्तरं नाहं पश्यामि। अतश्चापि संस्कृतेन भाषणीयं। बहु आरम्भदिवसेषु कतिपयैः शब्दैः अलम्। वयं यथा साहित्यं सृजामः, साहित्यस्य निबन्धं लिखामः, कथां कवितां लिखामः, तादृशेषु अवसरेषु आवश्यकं भवति, तादृशेषु अवसरेषु शब्दसम्पत् सुमहती आवश्यकी भवति, परन्तु दैनन्दिन व्यवहार सञ्चालनाय न तावत् आवश्यकम्। यथा पश्यतु, प्रत्यहं वयं कियतां शब्दानाम् उपयोगं कुर्मः, बहु अल्पैः शब्दैः अस्माकं कार्यं जायमानं भवति, अल्पैः शब्दैः। प्रातः उत्तिष्ठति, ह्यस्तनदिवसे यथा वर्तते दिनचर्या तथैव भवति, तस्य सञ्चालन, गृहं गच्छामि, खादामि, मम कृते चायं ददातु, तद् अस्ति, अद्य महत् शैत्यम् अस्ति, एवं सामान्यैरेव शब्दैः यथा अस्माकं व्यवहारः भवति, आरम्भकाले भवन्तोऽपि अल्पैः एव शब्दैः सामान्यैरेव वाक्यैः व्यवहारं कर्तुं चेष्टन्ताम्, परन्तु शनैः शनैः तस्य सामर्थ्यं वर्धते, इत्युक्ते शब्दसम्पत् अपि महती भविष्यति शनैः शनैः। अतः आरम्भकाले अस्माभिः भाषणं करणीयं। केन भाषणं करणीयं? संस्कृतेन भाषणं करणीयं। यद् भवतः चित्ते आगच्छति तस्य वाक्यस्य संस्कृतेन अनुवदनं चिन्तयतु, संस्कृतेन अहम् अनुवदामि, एवं रूपेण भवान् चिन्तयतु। तथा सति शनैः शनैः भाषायाः ज्ञाने जाते सति भाषायां ज्ञातायां सत्यां भवन्तः तत्रत्य विषयवस्तूनां बोधः सुकरतया बोधं कर्तुम् अर्हन्ति। कथम्? अहं वदामि। परन्तु भवान् अनुवाद माध्यमेन पठितुम् इच्छति चेत् महते कष्टसाध्यं भवति अध्ययनं। केवलम् अनूदितानां ग्रन्थानां साहाय्येन एव अहं
संस्कृतं पठामि इति एकः विभ्रमो दृश्यते जगति। स्वल्पतया अंशतः ज्ञानं स्यान्नाम, परन्तु अनूदितैः ग्रन्थैः लब्धं ज्ञानं न पूर्णतां भजते। इत्युक्ते सदैव अल्पत्वमेव भवति तस्य ज्ञानस्य। अतश्चापि वदामि, तर्हि संस्कृतेन वक्तव्यं जाटिल्यं भवेद् वा, वदनकाले दोषाः जायेरन् वा इत्यादिषु सन्दर्भेषु युष्माकं मा भूत् चिन्ता। एवं च एकं दृढं लक्ष्यम् आत्मसात् कर्तव्यं। पश्यन्तु, अस्माकं तयेव ऋषयः, अस्माकं पूर्वजान् सकृत् वयं स्मरामः। ये स्वर्लोके काचित् गंगा वहति स्म। यद्यपि पौराणिकी काचित् कथा भवेत् नाम तत्र वास्तविकत्वं पश्यतु मा वा पश्यतु, परन्तु चिन्तनं पश्यतु। भगीरथः कश्चन वर्तते, स स्वर्लोकस्थां गंगां धरायां प्रवाह्य, धरायाम् आनीय स्वकीयान् पुत्रान् मोक्षपदवीं दातुमिच्छति। तर्हि स तपः करोति, तस्य पुत्रः करोति। एवं सातत्येन परंपरया विहितेन तपसा सन्तुष्टः आशुतोषः गंगायाः भुवि अवतारणाय साहाय्यं विदत्ते। सुरलोकस्थां गंगाम् एव ये अस्माकं पूर्वजाः धरायां प्रवाहितवन्तः चेत् सामान्यतया नेपाली भाषा संस्कृतस्य अस्ति, संस्कृत भाषायां विशेषाः सन्ति, नेपाल्यामपि तेव शब्दाः प्राचुर्येण लभ्यन्ते। नेपाली भाषायां विद्यमानाः शब्दाः संस्कृते सन्ति। अतः द्वयोः भाषयोः सुमहत् साम्यं वर्तते, नैकट्यम् अस्ति। अतः संस्कृतम् अस्माकं कृते तावत् कठिनं न भवति। जर्मन देशीयानां कृते, चीन देशीयानां कृते येषां लिपि एव भिन्ना वर्तते, तेषां कृते किञ्चित् क्लिष्टा भवेत्, परन्तु नास्माकं कृते संस्कृतं कठिनं भवति। परन्तु एकं दृढं लक्ष्यं युष्माभिः पुरस्कर्तव्यम्, आदौ धर्तव्यम्। अहं संस्कृतेन एतावति काले कालनिर्धारणमपि भवेत्, नो चेत् श्रमशैथिल्यं भवति। कालनिर्धारणमपि भवेत्, नो चेत् तु श्रमशैथिल्यं जायते। किञ्चित् किञ्चित् मम एवञ्च पुनरपि कश्चन लघुकः विघ्नः आगतः। अस्तु, एकं दृढं लक्ष्यस्य विषये अपि तस्य दिनसीमाङ्कस्य विषये अपि अहं ब्रुवाणः आसम्। दिनानां सीमाङ्कनं करणीयं। कथम्? अहम् एतावत्सु दिनेषु, अहम् एतावति काले संस्कृतेन वदामि इति अहं 2 मासाभ्यन्तरे संस्कृतेन वदिष्यामि, मासत्रयाभ्यन्तरे संस्कृतेन वदिष्यामि। अस्तु नाम मम इतरत् कार्यबाहुल्यम् अस्ति, अतः अहं 6 मासेषु संस्कृतेन वदामि इति एकं लक्ष्यनिर्धारणं भवन्तः कुर्वन्तु। अहं वदामि, सततं नम्रीभूय प्रार्थयामि। तदनन्तरं कति दिनानि सन्ति, दिनानां गणनां कुर्वन्तु, दिनानि गणयन्तु। तर्हि तेषु दिवसेषु एकस्मिन् दिने कियत् अध्येतव्यं, कियत् अभ्यसनीयम् एतस्य निर्धारणं कुर्वन्तु। अनन्तरं लक्ष्यम् आत्मसात् भवति। आरम्भकाले दोषाः जायन्ते, कटविघ्नाः आगच्छन्ति, तान् सर्वान् अपि क्लेशकरान् विषयान् सम्मुखीकृत्य एव अग्रे गन्तव्यम्। अहं विषयेऽस्मिन् एकं श्लोकम् उदाहरामि। रत्नैर्महार्हैस्तुतुषुर्न देवाः न भेजिरे भीमविषेण भीतिं, सुधां विना न प्रययुर्विरामं, न निश्चितार्थात् विरमन्ति धीराः इति एकं नीतिपद्यमस्ति। तत्र किम् उच्यते? देवासुर संग्रामः प्राचलत् कदाचित्। देवासुर संग्रामः, देवाः एकत्र आसन्, असुराः दैत्याः अपरत्र आसन्। तयोः मध्ये पारस्परिकं सुमहत् युद्धम् अजायत। युद्धकाले समुद्रमन्थनं करणीयं, तदनन्तरं ततः सुधापानं भविष्यति। अमृते पीते सति यूयं सर्वेपि अमराः भविष्यतः। तत्पश्चात् यावदपि युद्धं कुर्वन्तु तेन न काचित् अपि हीयते इति भगवता विष्णुना आदिष्टम्। अनन्तरं ते अमृतमथनाय उद्यताः अभूवन्।
अमृतमथन काले एकत्र देवाः अपरत्र दानवाः मंदराचल पर्वतं निधाय ते समुद्रमन्थनम् आरब्धवन्तः। परन्तु प्रथमे एव काले अमृतम् आगतं वा न खलु, तत्र तु एकं विषम् आगतं। विषम् इत्युक्ते जहर इति भाषायाम् उच्यते, विषम् आगतं तत्र। तस्य विषस्य कारणेन देवा भयं न प्राप्तवन्तः, भयं न कृतवन्तः। अरे विषम् आगतं, हालाहलं विषं वर्तते, एतेन अस्माकं आरोग्यनाशो भवति, वयं पलायनं कुर्मः इति न केऽपि चिन्तितवन्तः। सर्वेपि विषस्य कृते उपायं चिन्तितवन्तः। तत्पश्चात् मध्ये मध्ये तत्र राक्षसाः आविर्भूवन्, अन्य दुष्टतत्त्वानि अन्यानि अपि आगतानि। ते समुद्रमन्थनं न त्यक्तवन्तः। ज्ञायते किल, शनैः शनैः ध्यानं कुर्वन्तु। एवञ्च मध्ये मध्ये पुनः अन्यानि वस्तूनि आगतानि, तेषां लाभद्वारा अपि देवाः नैव प्रीतिं जग्मुः। रत्नैर्महार्हैः 14 रत्नानि आगतानि, तैः रत्नैः अपि देवाः तुष्टिं न प्राप्तवन्तः। तदनन्तरं पुनः किम् आगतं, तदनन्तरं विषम् आगतं, विषम् अपि प्राप्य देवा भयं न प्राप्तवन्तः। अनन्तरकाले यदा निरन्तरं ते समुद्रमन्थनं कर्तुं इच्छां प्रकटीकृतवन्तः, तस्मिन् कर्मणि सन्नद्धाः अभूवन्। तत्पश्चात् अन्तिमकाले अमृतम् आगतम्। अमृतं तेषां लक्ष्यम् आसीत्, अमृतपानं तेषां लक्ष्यम् आसीत्। अमृतं प्राप्यैव सुधां लब्ध्वा एव देवा तत् कार्यात् विरताः अभूवन्। अस्माकम् अमृतपानं किं वर्तते, इदानीं विमलदाहालवर्य कर्तृकम् इदम् अनुष्ठानं वर्तते। अस्य अनुष्ठानस्य लक्ष्यं किम् अस्ति, अमृतपानं। कीदृशम् अमृतपानं, संस्कृतामृतपानं, संस्कृतस्य अमृतपानं। संस्कृतवाङ्मये उपनिस्थितं माधुर्यं मधुरम् अमृतम् अस्माकं लक्ष्यम् अस्ति चेत् न भेतव्यम्, धैर्यम् अपेक्षितं, पदस्खलनम् मा भूत्। एवं शनैः शनैः संस्कृतेन भवन्तः वक्तुं, भाषितुं, व्यवहर्तुं, लेखितुं पारयन्ति। भाषाज्ञानाय 4 सोपानानि भवन्ति। श्रवणं, श्रवणं, श्रवणम् आदौ, श्रवणं ध्यानेन श्रवणं, गुरोर्व्याख्यानं महता अवधानेन श्रोतव्यं, सावधानं श्रोतव्यं। तत्पश्चात् श्रवणं, तत्पश्चात् किं, मननम्, श्रवणं, श्रवणं, तत्पश्चात् किं, पठनं, श्रवणं, श्रवणं, पठनं, भाषणं, भाषणं, श्रवणं, भाषणं करणीयं। तत्पश्चात् वक्तव्यं, वक्तव्यं, स्वेन ज्ञातं विषयं चित्ते धर्तव्यं। कश्चन मननं वदन् आसीत्, चित्ते धर्तव्यं, सम्यक्तया स्थापनीयं, तस्य लेखनं करणीयम्। एतावता 4 सोपानानि सम्यक् येन अधिगतानि स एव संस्कृतेन वक्तुं क्षमते। एवञ्च तर्हि एतावन्तं सुमहान्तं यत्नं वयं किमर्थं संस्कृतस्य कृते कुर्मः इति एकः प्रश्नः भवता मम रामस्य हरेः शम्भुः राज्ञः समेषां पुरतः बलात् उपतिष्ठते। कः प्रश्नः ज्ञायते? प्रश्नो वर्तते, एतावता यत्नेन किमर्थं संस्कृतम् अस्माभिः पठनीयम् इति चेत्, संस्कृते अस्माकं सर्वस्वम् अस्ति। संस्कृते ज्ञाते सत्येव वयम् आध्यात्मिक वस्तुनः अन्तं प्रवेष्टुं पारयामः, नो चेत् नैव। एकं पद्यं वदामि, एकं पद्यं वदामि। संस्कृते स्थितं ज्ञानं लब्धुं, संस्कृते विद्यमानं ज्ञानम् आसादयितुम् अस्माभिः सर्वापेक्षया इतराणि कार्याणि संसाध्य एव, इतराणि कार्याणि सर्वं त्यक्त्वा इति न, स्वेन आजीविकार्थं क्रियमाणं कार्यम् अनुवर्त्य एव संस्कृतस्य कृते प्रत्यहं प्रतिदिनं 1 घण्टात्मकं कालं भवन्तः यच्छन्तु, 1 घण्टात्मकं कालं यच्छन्तु।
गुरोः व्याख्यानं श्रुत्वा अनन्तरं गृहकार्यार्थम् 1 घण्टां स्थापयन्तु। ममापि एकः दोषो वर्तते, अहं किञ्चित् जवेन वदामि, जवेन शीघ्रतया वदामि। तत्र शनैः शनैः वक्तव्यं, यदि इदानीम् आरभ्य तदर्थमपि यते। एवञ्च संस्कृतस्य एकं वैशिष्ट्यम् अस्ति यत् संस्कृते यत् पश्यतु भवान्, एकं पश्यतु, तत्र कश्चन निधिरेव निहितो भवति। वदामि वा, राजर्षि इति अस्ति। राजर्षि राजर्षि इति पदं वर्तते, एकमेव पदं यद्यपि, परन्तु अत्र काचित् महती विपुला संस्कृतिर्निहिता अस्ति। तत् कथं? राजा भूत्वापि, यः राजा भूत्वापि ऋषितुल्यम् आचरति। राजा वर्तते, राजभिः किं क्रियते? भोगादिषु आसक्तिर्दीयते, परन्तु राजा सन् अपि यः ऋषितुल्यं जीवनं करोति, भोगादिषु मनः न करोति, स राजर्षि भवति। राजर्षि ज्ञायते? एवम् एकं पदं वर्तते, परन्तु तत्र काचित् संस्कृतिर्निहिता भवति। भगीरथ यत्नः इति वदति, तत्र यद्यपि पदम् एकं, परन्तु तस्य सन्देशः सुमहान् अस्ति। अतः अल्पेन यत्नेन, अल्पैः अक्षरैः महान्तम् अर्थं द्योतयितुं यदि काचित् क्षमा भाषा जगति अस्ति चेत् सा संस्कृतभाषा इति वयं केवलं न, अपि तु वैदेशिकाः अपि, तत्तद्देशीयाः अपि, पाश्चात्याः विद्वांसोऽपि ऐकमत्येन स्वीकुर्वन्ति। अल्पैः शब्दैः संस्कृतं बहु विपुलं ज्ञानं ददाति अस्मभ्यं। अल्पैरेव शब्दैः, अधिकाः शब्दाः तदर्थं नापेक्षन्ते। अतः तादृशं गुणवत्वं चिन्तनं संस्कृते अस्ति। अहं पुनः एकं विचारं वदामि। सप्तपदी सिद्धान्त इति कश्चन वर्तते। सप्तपदी सिद्धान्तः इति, सप्तपदी इत्युक्ते सप्तानां पदानां समाहारः सप्तपदी। समाहार द्वन्द्व समासः, सप्तपदानि। परन्तु सप्तपदी सिद्धान्तः कः अस्ति? कश्चन भवता अपरिचितो जनो वर्तते, यं भवान् न परिचिनोति, तादृशः कश्चन गूढ अज्ञः जनो वर्तते, स भवता न ज्ञायते, पर स आगत्य प्रथमकाले, प्रथमे सन्दर्शने सप्तपदानि कथं प्रयुङ्क्ते, कीदृशानि सप्तपदानि प्रयुङ्क्ते, तद्वारैव तस्य मानसं ज्ञातं भवति, तस्य प्रवृत्तिर्ज्ञाता जायते। स दुष्टो वर्तते उताहो सज्जनोऽस्ति इत्येतस्य परिबोधोऽपि तेन आदौ प्रयुक्तानां सप्तपदानां बलात् भवति स्म। सप्तपदी एतस्य सिद्धान्तस्य अर्थद्वयं भवति। सप्तपदानि स्थापयेत्, गमनकाले पायिला इति पदानि इति एतस्य द्वितीयार्थः। कथं चलति सः, तस्य भङ्गिमा हावभावादयः कथं सन्ति, तद्वारापि तस्य परिबोधो भवति। अतः सप्तपदी सिद्धान्त इति वर्तते कश्चन। सप्तपदी सिद्धान्त यथा अस्ति, अतः अस्माकं संस्कृते तथाविधं ज्ञानं विज्ञानं वर्तते। तस्य पदेषु आडम्बरो दृश्यते वा, सारल्यं दृश्यते वा, स कथम् आदर भावो दृश्यते वा, कथम् अस्ति इति तद्वारा परिबोधो भवति। एवञ्च संस्कृते अस्य एकम् अन्यत् अहं महत्त्वं वदामि। कश्चन संस्कृतशिक्षा दुःखात् आविर्भवति, दुःखात् आविर्भवति, सुखपर्यन्तं गच्छति, दुःखात् आविर्भवति। कथं? गुरुकुलादिषु स्थेयं भवति स्म पूर्वम्। अधुनातनकालं न वदामि, पूर्वतनं कालं वदामि। पूर्वकाले किं भवति? ऋषीणां कुलं प्रति गन्तव्यम्, एकस्मिन् घोरे वने स्थितं भवति गुरुकुलं। गुरुकुले गत्वा किं कुर्वन्ति स्म छात्राः? तत्र दुःखं सम्मुखीकृत्य ज्ञानं लभन्ते स्म। कीदृशं दुःखं? गुरुकुले तु मातरौ पितरौ न भवतः, बान्धवाः अपि न भवन्ति। अतः तत्र गावो भवन्ति, गवां सेवा विधेया, गुरूणां शुश्रूषा विधेया,
गुरुमातॄणामपि शुश्रूषा विधेया तद् हवनादिकं कार्यं कुर्वन्ति स्म तदर्थं भोजननिमित्तमपि अग्निपाकार्थमपि तत्र समिधां संग्रहणं करणीयम् अतः तत् काष्ठानाम् अन्वेषणाय वनं प्रति गन्तव्यं प्रातः 4 एव उत्थातव्यं ब्रह्ममुहूर्ते एव एतत् कष्टं सोढुं सज्जीभूय गत्वा अनन्तरं गुरूणाम् उपदेशबलात् किञ्चन ज्ञानं लभ्यते स्म दुःखेन साकं परिचयं कारयन्ति स्म संस्कृतनिकाये पूर्वम् अद्यत्वे आधुनिकी शिक्षा किं वर्तते कीदृशी अस्ति सुखात् आविर्भवति बाल्यात् एव सुखस्य अनुभूतिर्भवति अनन्तरं दुःखपर्यन्तं गच्छति सुखात् आरभ्य दुःखपर्यन्तं गच्छति अनन्तरं यावत् बालः वर्धते तावत् दुःखं सम्मुखीकरोति अस्माकं शिक्षा आदौ दुःखं सोढ्वा अनन्तरं स दीक्षितो भूत्वा स्नातको भूत्वा यदा गृहं प्रति आगच्छति तदा तु तस्य यावदपि दुःखं भवतु सः सहजतया सोढुं शक्नोति सहते सहजतया तथाविधं सामर्थ्यम् उत्पाद्य प्रेषयन्ति स्म अहं बहु वैज्ञानिकं तथ्यं वदामि एवञ्च प्रेषणकाले दीक्षा प्रदानकाले गुरवो वदन्ति स्म किं वदन्ति स्म सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः मातृदेवो भव पितृदेवो भव आचार्य देवो भव एवं विधरीत्या शिक्षणं कुर्वन्ति स्म भवान् सत्यं वदतु लोकेषु गत्वा यदि भवान् असत्यं वदेत् चेत् अस्माकं का दशा भवेत् मर्यादायाः अविरक्षणं कथं भवेत् सत्यं वक्तव्यं गृहे कश्चन आगच्छेत् चेत् अतिथिरूपेण तस्य आदरो विधेयः इत्यादिषु ते विषयेषु वर्य किञ्चित् अत्र समयस्य परिसीमा अस्ति अतः पुनः वयं प्रविशामः एकवारं सर्वे छात्राः अनिवार्यरूपेण आगच्छन्तु फेरि रिजोइन गरौँ है सबैले